सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा. दशकम् 69 रासक्रीडे. केशपाशधृत केशपाशधृत पिञ्चिकावितति पिञ्चिकावितति सञ्चलन् मकरकुण्डलं सञ्चलन् मकरकुण्डलं हारजाल हारजाल वनमालिकाललितं वनमालिकाललितम् अङ्कराकघनसौरभम् अङ्कराकघनसौरभम् पीतचेलधृत पीतचेलधृत काञ्चि काञ्चितं काञ्चि काञ्चितम् उधञ्चतं सुमणिनूपुरम् उधञ्चतं सुमणिनूपुरम् रासकेलि रासकेलि परिभूषितं तव हि परिभूषितं तव हि रूपमीश कलयामहे रूपमीश कलयामहे. तावदेव तावदेव कृतमण्डने कृतमण्डने कलित कञ्चुलीक कलित कञ्चुलीक कुचमण्डले कुचमण्डले कण्ठलोल कण्ठलोल मणिकुण्डले मणिकुण्डले युवति मण्डलेत परिमण्डले भवति मण्डलेत परिमण्डले. अन्तरासकल अन्तरासकल सुन्दरीयुगलं सुन्दरीयुगलम् इन्दिरारमण सञ्चरन् इन्दिरारमण सञ्चरन् मञ्जुलां तदनु मञ्जुलां तदनु रासकेलिमयि रासकेलिमयि कञ्चनाम समुपातथा कञ्चनाप समुपातथा. वासुदेव तव वासुदेव तव पासमानमिह पासमानमिह रासकेलिरससौरभं रासकेलिरससौरभं धूरतोऽपि खलु धूरतोऽपि खलु नारदाकथितं नारदाकथितम् आकलय्य कुतुकाकुला आकलय्य कुतुकाकुला. वेषभूषण वेषभूषण विलासपेशल विलासपेशल विलासिनी शतसमावृता विलासिनी शतसमावृता. नाकतो युग नाकतो युगपथागता वियति नाकतो युगथा नाकतो युगपथागता विपति वेगतोतसुरमण्डली वेगतोतसुरमण्डली. नाकतो युगपथागता वियति वेगतोतसुरमण्डली. वेणुनाथकृत वेणुनाथकृत तानधानकल तानधानकल कानरागगतियोजना कानरागगतियोजना. लोपनीय लोपनीय मृदुपादपादकृत मृदुपादपादकृत तालमेलनमनोहरं तालमेलनमनोहरं. पाणिसङ्क्वणित पाणिसङ्क्वणित कङ्कणञ्च मुहुः कङ्कणञ्च मुहुः। रंसलम्पितकराम्बुजं रंसलम्पितकराम्बुजं पाणिसङ्क्वणित कङ्कणञ्च मुहुरंसलम्पितकराम्बुजं श्रोणिबिम्ब श्रोणिबिम्ब चलधं परं भजत चलधं परं भजत रासकेलिरसडम्बरं रासकेलिरसडम्बरं श्रद्धया विरचि तानुघानकृत तानुघानकृत तारतारमधुरस्वरे तारतारमधुरस्वरे नर्धनेत नर्धनेत ललिताङ्कहार ललिताङ्कहार लुलित लुलिताङ्कहार लुलिताङ्कहार मणिभूषणे मणिभूषणे नर्धनेत ललिताङ्कहार लुलिताङ्कहार मणिभूषणे सम्मदेन कृत पुष्पवर्षमल पुष्पवर्षमल मुन्मिषत्ति विशतां कुलं मुन्मिषत्ति विशतां कुलं चिन्मये त्वयि निलीयमानमिव निलीयमानमिव सम्मुमोहसवधूकुलं सम्मुमोहसवधूकुलं स्विन्नसन्नतनु वल्लरीततनु वल्लरीततनु स्विन्नसन्नतनु वल्लरीततनु कापि नाम पशुपाङ्गना कापि नाम पशुपाङ्गना कान्तमंसमबलम्पते मबलम्पते स्म तव ममलम्पते स्म तव कान्तमंसमबलम्पते स्म तव तान्तिपारमुकुलेक्षणा तान्तिपारमुकुलेक्षणा काचिताचलित कुन्तलानव कुन्तलानव पटीरसार घनवसौरभं पटीरसार घनवसौरभं काचिताचलित कुन्तलानव पटीरसार घनवसौरभं वञ्चनेन तव सञ्चुचुम्ब भुजमञ्चितोर् पुलकाङ्कुरा पुलकाङ्कुरा वञ्चनेन तव सञ्चुचुम्ब भुजमञ्चितोर् पुलकाङ्कुरा कापि कण्ठभुवि सन्निधाय निजकण्ठमाकुलितकुण्डलं निजकण्ठमाकुलितकुण्डलं पुण्यपूर निधिरन्ववापतव पुण्यपूर निधिरन्ववापतव युगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य तथुरङ्गना किमुन सम्मतोन्मत दशान्तरं त्वामवाप्य तथुरङ्गना किमुन सम्मतोन्मतदशान्तरं गानमीशविरतं क्रमेण किल वाद्यमेलनमुपारतं ब्रह्मसम्मद रसाकुला सतसि रसाकुला सतसि केवलं नृतुरङ्गनाः केवलं नृतुरङ्गनाः नावितन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कथं भगं दिवि विलम्बितं किमपरं ब्रुवे गानमेष विरतं क्रमेण किल वाद्यमेलन मुपारतं ब्रह्मसम्मत रसाकुला सतसि केवलं नृधुरङ्गनाः नावितन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कथं भगं दिवि विलम्बितं किमपरं ब्रुवे। मोतसीम्नि भुवनं विलाप्य विकृतिं समाप्य च ततो विपो केलिसंवृतित निर्मलाङ्ग नवकर्मलेश शुभकात्मनां मन्मदासहन चेतसां मन्मदासहन चेतसां पशुपयोषितां सुकृतचोदितः मन्मदासहन चेतसां पशुपयोषितां सुकृतचोदितः तावता कलित मूर्तिरादतित मारवीर परमोत्सवान् केलिपेत परिलोलितापि रतिलालितापि रपलालिभिः केलिपेत परिलोलितापि रतिलालितापि रपलालिभिः स्वैरमीशननु शूरजापयसि चारुनाम विकृतिं व्यथा काननेऽपि च विशारिशीतल किशोरमारुत मनोहरे शूणशौरभ मये विलेशित विलासिनीशत विमोहनं केलिपेत परिलोलितापि रति लालितापि रपलालिभिः स्वैरमीशननु शूरजापयसि चारुनाम विकृतिं व्यथाः काननेऽपि च विशारिशीतल किशोरमारुतमनोहरे शूनशौरभमये विलेसित विलासिनीशत विमोहनम् कामिनीरितिः यामिनीषु खलु कामनीयकनिते भवान् पूर्णसंहधर सार्णवं कमपि योगिगम्यमनुभावयन्। योगिकं यमनुभावयन्। ब्रह्मशङ्कर ब्रह्मशङ्कर मुखानभीह मुखानभीह पशुपाङ्कनासु पशुपाङ्कनासु बहुमानयन् बहुमानयन्। भक्तलोक भक्तलोक कमनीयरूप कमनीयरूप कमनीय कृष्ण परिपाहि मां कमनीय कृष्ण परिपाहि मां। कामिनीरितिः यामिनीषु खलु कामनीयकणिते भवान्। पूर्णसम्मधरसार्णवं कमपि योगिकं यमनुभावयन्। ब्रह्मशङ्कर मुखानभीह पशुपाङ्कनासु बहुमानयन्। भक्तलोककमनीयरूप कमनीय कृष्ण परिपाहि माम्। The last line 3 times. Shri हरये नमः, श्री हरये नमः, श्री हरये नमः।